ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 58 पाठः गतपाठः प्रवृत्तः। अस्मिन् 58 पाठे तत्र थकारान्तेषु अग्निमथ् इति शब्दः अस्माभिः पठितः। तस्य रूपाणि अग्निमत्, अग्निमद्, अग्निमथौ, अग्निमथः इत्यादीनि साधितानि अग्निमद्भ्याम् इत्यादीन्यपि। यत्र तु इदितधातुः संक्लेशनयोः इति स्वीक्रियते अग्नि उपपदे सति, तत्र तु अग्निमन्थौ, अग्निमन्थः इत्यादीनि रूपाणि भवन्ति इति व्याख्यायां तत्र कश्चन विशेषः दृष्टः। तदनन्तरं तत्र चकारान्तानां शब्दानां निरूपणम् आरब्धं। तस्य च पठनम् अस्माभिः आरब्धं। तत्र आदौ तत्र प्राच इति शब्दः, प्राञ्च इति शब्दः स्वीकृतः। तत्र मूलतः रूपसिद्धिः दृष्टा। ऋत्विक् इत्यादि उणादि इति सूत्रेण अञ्चेः सुपि उपपदे क्विन् इति पूर्वं पठितं सूत्रं। तत्र पूर्वम् उक्तं च यत् किं किम् अत्र निपात्यते, तत्र चकारान्तशब्दस्य यथाक्रमं स्मरणं कृत्वा अत्र उपस्थापितवान् ग्रन्थकारः। तत्रापि अञ्च इत्यवस्थायां क्विनि परतः अनिदितां हलोपधायाः क्ङिति इति अग्रिमं सूत्रं तत्र अस्माभिः पठितं। तेन तस्य च सूत्रस्य अर्थः दृष्टः यत् हलन्तानाम् अनिदिताम् अङ्गानाम् उपधायाः नस्य लोपः स्यात् किति ङिति च। अतः अञ्च इत्यवस्थायां तत्र नकारस्य लोपानन्तरं अच् इति स्थितिः लब्धा। ततः सुप्रत्यये परतः अस्माभिः तत्र उगिदिचां सर्वनामस्थाने धातोः इत्यनेन नुम् विहितः। ततः सोर्लोपः जातः। ततः संयोगान्तस्य लोपः इत्यनेन चकारस्य लोपः जातः। ततः क्विन् प्रत्ययस्य कुः इत्यनेन नकारस्य तत्र कुत्वेन नकारः सम्पन्नः। निष्पन्नं रूपं प्राङ् इति अस्माकं पुरतः प्रथमाविभक्तेः एकवचने लब्धः। निष्पन्नं रूपं लब्धम्। ततः द्विवचने तत्र प्राञ्च औ इत्यवस्थायां तत्र नुमागमे सति, नाम आदौ अनिदिताम् इत्यादि सूत्रेण न लोपः, ततः नुमागमः, तस्य नुमः अनुस्वारः परसवर्णश्च तत्र विहितः, प्राञ्चौ इति रूपं साधितम्। एवञ्च सुटिपरतः आहत्य नाम पञ्चरूपाणि प्राङ्, प्राञ्चौ, प्राञ्चः, प्राञ्चं, प्राञ्चौ इति पञ्चरूपाणि साधितानि। तत्र शसादौ तावत् शसविभक्तिः यदा परतः भवति तदा किं रूपं तत्र भवितुम् अर्हति अथवा किं रूपं तत्र भवति इत्यत्र प्रक्रियायां यथा सूत्रं यथा योग्यम् अस्माभिः विमर्शः क्रियमाणः वर्तते। तत्र ततः अग्रे गतपाठे सूत्रम् अस्माभिः पठितं नाम अचः इति सूत्रं पठितं। नाम द्वितीया बहुवचने अच् अस् इत्यवस्थायाम् अचः इति सूत्रस्य अर्थः दृष्टः। लुप्तनकारात् अञ्चतेः भस्य अकारस्य लोपः स्यात् इति। ततः प्रच् अस् इति स्थितिः प्राप्ता।
तदनन्तरं तत्र प्र इत्यत्र नाम च इत्यस्मात् पूर्वं प्र इत्यस्य अकारस्य दीर्घः भवतु। तत्र दीर्घत्वसम्पादनाय सूत्रम् अस्माभिः अग्रे आरब्धं चौ इति। अत्र चौ इत्यत्र सप्तमी विभक्तिः भवति चु इति शब्दस्य। तर्हि तेन चु इत्यनेन शब्देन तत्र किं ज्ञेयं, किं सः चवर्गः वा अथवा किं तत्र विवक्षितम् इति चेत् तत्र व्याख्यानबलात् तत्र तादृशः अञ्चु इति धातुः यस्य अकारस्यापि लोपः जातः भवति, नकारस्यापि लोपः जातः भवति, तत्र तादृशस्य अनुबन्धसहितस्य चु इत्यस्य धातोः निर्देशार्थं तत्र चु इत्यस्य सप्तम्यन्ततया प्रयोगः कृतः वर्तते इति अस्माभिः गतपाठे ज्ञातम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः स्पृष्टाः। अचः अच इत्यञ्चुधातोः अनिदिताम् इति लुप्तनकारस्य षष्ठ्यन्तं भस्य इति अधिकृतम् अल्लोपो नः इत्यतः अल्लोप इत्यनुवर्तते तदाह लुप्तेति इत्यकारलोपे प्रच अस इति स्थिते चौ अञ्चुधातोः उकारान्तस्य लुप्तनकारस्य चौ इति सप्तम्यन्तम् इति। पदं परिचायितं चौ इत्यत्र किं प्रातिपदिकं तस्य च अर्थः कः नाम चु इत्यनेन किं गृहीतम् इति व्याख्यात्र परिचायितम्। एतावान् विषयः तत्र अस्माभिः गते पाठे पठितः। अयञ्च अस्माकं क्रमे प्रकरणस्यास्य नाम हलन्तपुंलिङ्गप्रकरणस्यास्य तत्र अष्टपञ्चाशत्तमः पाठः सम्पन्नः। अधुना तावत् अस्माकं क्रमे तत्र नवपञ्चाशत्तमः पाठः अग्रे भवति आरब्धः। समीचीनं। तत्र नवपञ्चाशे अस्मिन् पाठे वयं गतपाठे आरब्धं सूत्रं चौ इति तस्य अर्थं प्रति गच्छन्तः स्मः। अधुना तत्र व्याख्या अनुसर्तव्या। व्याख्याता कथयन् अस्ति ढ्रलोपे इत्यतः पूर्वस्य दीर्घोणः इति अनुवर्तते। नाम ढ्रलोपे इति एतावदेव सूत्रं न, ढ्रलोपे पूर्वस्य दीर्घोणः इति समग्रं सूत्रं, यच्च सूत्रम् अस्माभिः पूर्वं पठितं वर्तते। सम्यक् कथयति नाम ततः पूर्वस्य दीर्घः अणः इत्येतत् पदत्रयम् अनुवर्तते इति भावः। कथयति तदाह नाम अतः कथयति किं लुप्तेति नाम आहत्य सूत्रस्य अर्थः क्रियते। अधुना मूले द्रष्टव्यः अर्थः लुप्ताकारनकारे अञ्चतौ परे नाम तादृशः अञ्चधातुः यदा परतः भवति यस्य अकारोऽपि लुप्तः वर्तते नकारोऽपि लुप्तः वर्तते तर्हि किम् अवशिष्टं वर्तते च इति। अनुबन्धस्य तु ग्रहणं न भवति। एवं खलु अनेकान्ताः अनुबन्धाः इति नियमानुसारं तद्विषये किञ्चित् श्रुतम् अस्माभिः संज्ञाप्रकरणादिषु एकान्ताः अनुबन्धाः अनेकान्ताः अनुबन्धाः इति पक्षद्वयं वर्तते। तद्विषये विस्तरेण कदाचित् उद्ग्रन्थेषु द्रष्टुं शक्यते अथवा अग्रे कदाचित् उच्येत। नाम अनुबन्धाः असहायाः भवन्ति नाम तेषां परिगणनं न क्रियते। अन्तशब्दः तत्र अवयववाची भवति।
न अवयविनः न भवन्ति, तेषां परिगणनं न क्रियते इति। अस्तु, अयं विषयः एवमेव उक्तः अत्र स्मरणे आगतः, सा परिभाषा स्मरणे आगता अनेकान्ता अनुबन्धः इति। यद्यपि एतं विषयं वयं सुष्ठु जानीमः, नायं नूतनः विषयः अस्माकं भवतु नाम। पुनः सूत्रार्थं प्रति आगच्छामः। लुप्ताकारनकारे अञ्चतौ परे पूर्वस्य अणः दीर्घः स्यात्। पूर्वं विद्यमानः यः अण् वर्तते तस्य दीर्घो भवति इति। एवं खलु। तर्हि किं कथयति मूले पश्यन्तु। प्राच इति सिद्धं खलु। तर्हि का स्थितिः आसीत्? च अस्। लुप्ताकारनकारः च इति परतः वर्तते, ततः पूर्वम् अण् अस्ति, स च प्र इत्यत्र रेफोत्तरवर्ती अ अस्ति। एवं खलु। तस्य दीर्घः भवति प्रा च अस्, प्राचस्। सस्य ऋत्वे विसर्गे सति प्राचः। इदानीं रूपसिद्धेः अनन्तरम् अस्माकं बुद्धौ जिज्ञासा इयं स्यात् यत् किं भोः अत्र आदौ तत्र अचः इत्यनेन अकारलोपः कृतः, तदनन्तरं चौ इत्यनेन दीर्घार्थं सूत्रम् आरब्धं। किमिदं सर्वम् आवश्यकं वा? प्र अच् अस् इत्यवस्थायामेव सवर्णदीर्घं करोति स्म। प्राचस् इत्यत्र सस्य ऋत्वे विसर्गे सति प्राचः इति प्रयोगः सिद्ध्यति स्म एव किल। वा न वा? किमर्थम् अत्र एतत् सूत्रद्वयम् आनीय मध्ये एवं रीत्या कार्याणि कृतानि? गौरवमेव भाति खलु। तच्छङ्का परिहारपूर्वकं कथयन्नस्ति। तच्छङ्का परिहारपूर्वकं व्याख्याता कथयति, यद्यपि अचः इत्यल्लोपस्य चौ इति दीर्घस्य चाभावे अपि सवर्णदीर्घेण प्राचः इति सिद्ध्यति। वा न वा? चौ इति इत्यनेन यः दीर्घः कृतः, अचः इति अल्लोपस्य नाम तस्य अकारस्य लोपः क्रियते आदौ केन? अचः इत्यनेन। तदनन्तरं चौ इत्यनेन दीर्घः क्रियते, ततः पूर्वं विद्यमानस्य अणः। तथापि सवर्णदीर्घेण प्राचः इति रूपं सिद्ध्यति। सत्यम्, अङ्गीकुर्मः। तथापि अर्धाङ्गीकारेण अग्रे कथयति व्याख्याता, नाम पूर्णतया नाङ्गीकुर्मः। सिद्ध्यति सत्यं, तथापि आवश्यकता अस्ति अनयोः द्वयोः विधानयोः। कथयति, प्रतीचः इत्याद्यर्थं सूत्रम्। एवं खलु। तद् अनुपदमेव स्पष्टीभविष्यति। किञ्चित् वदामि अत्रैव, छिन्नसंशयत्वम् अत्रैव भविष्यति। प्रति उपसर्गपूर्वकः तदेव अञ्चधातु तस्य अच् आयाति, तत्र अकारस्य लोपः भवति। प्रति च अस्, प्रति इत्यत्र इकारः ह्रस्वः वर्तते। अकारस्य लोपानन्तरं चौ इत्यनेन प्रति इत्यत्र विद्यमानस्य इकारस्य दीर्घो भवति। यतोहि चौ परतः पूर्वस्य अणः दीर्घः इति तत्र उच्यते। एवं खलु। अतः प्रतीच् अस्प्रतीचस् इति रूपं सिद्धं भवति। तर्हि प्रतीचः इत्यादि प्रयोगेभ्यः, नाम तस्य प्रयोगस्य सिद्ध्यर्थम् अचः चौ इत्येतत् सूत्रद्वयमपेक्षितम्। अतः प्रकृते तयोः निमित्त
निमित्तेषु सत्सु न्याय्यत्वात् तयोः एव प्रयोगः कृतः सवर्णदीर्घापेक्षया इति भावः। एवं खलु एतदर्थं सूत्रद्वयम् आरब्धं वर्तते। यद्यपि सूत्रकारः अपि जानाति, ग्रन्थकारोऽपि जानाति, अकस्सवर्णदीर्घ इत्यनेनापि रूपसिद्धिः भवितुम् अर्हति, तथापि अन्यत्र व्यवस्थां कुर्वतोः अनयोः सूत्रयोः प्रकृते न्याय्यत्वात् नाम अकस्सवर्णदीर्घादीनामपेक्षया अनयोः एव अत्र प्रवृत्तिः उचिता इति तयोः उचितं समयं स्थानं च दृष्ट्वा अत्र उपस्थापनं कृतं ग्रन्थकारेण। सम्यक्। अग्रे किं कथयति पश्यामः। आम्, प्राग्भिः प्राचे प्राचोः नाम आम् अग्रे अन्यानि रूपाणि वदन् अस्ति तावदेव। तर्हि अस्माभिः वयं क्व स्मः, बहुवचने स्मः, द्वितीया बहुवचने। ततः पूर्वं सम्बोधनमपि अत्र स्मर्तव्यं। हे प्राङ्, हे प्राञ्चौ, हे प्राञ्चः, तत्र विशेषः नास्ति। प्रथमावदेव सम्बोधनप्रथमा अपि भवति। समीचीनं। ततः तृतीया विभक्तेः एकवचने किं रूपं? प्राचा। यत्तु प्राचोक्तं, प्राचा उक्तम् इति उदग्रन्थेषु श्रूयते खलु प्रयोगः, सः एवं सिद्ध्यति। कौमुद्यामपि श्रूयते मूले, यत्तु प्राचा उक्तं तन्न, एवं नाम प्राचीनेन यदुक्तं वैयाकरणेन इति भावः। तर्हि तत्र तृतीया विभक्तेः एकवचने प्राचा भवति, यतोहि तदेव तत्र न लोपस्य कृते, अच् इत्यस्य अलोपस्य कृते, दीर्घस्य च कृते सर्वाणि निमित्तानि अत्र लभ्यन्ते। अतः प्रकृते तदेव अनिदितां हरोतः या लोपः इति अचः चौ इति यथा पूर्वम् अत्र प्रवर्तयितुं शक्यते। नाम प्राच् एतावत् पर्यन्तं कार्यं पूर्ववदेव अस्ति इति भावः। यत्र यत्र अजादिविभक्तिः परतः वर्तते तत्र तत्र प्राचा द्विवचने। अहं पूर्वमग्रे गतवान्, इतः पूर्वं पङ्क्तिः अस्ति खलु प्राग्भ्याम् इति। सम्यक् सम्यक्, पुनः पृष्ठे गन्तव्यं। परन्तु प्राचा इति तु सम्यगेव उक्तं, यतोहि तद् मूले नास्ति। द्विवचने नाम तृतीया द्विवचने किं रूपं? प्राग्भ्याम्। एवं खलु तत्र कथयति प्राचभ्याम् इति स्थिते चोः कुः इति कुत्वं। सम्यक्। चकारस्य ककारः। एवं खलु कथयति क्विन् प्रत्ययस्य कुः इति कुत्वस्य असिद्धत्वात्। नाम चोः कुः इति तत्र त्रिपाद्याः एव विषयः खलु, न वा? तत्र अष्टमाध्यायस्य द्वितीयपादस्य त्रिंशं सूत्रं भवति। किञ्च इदं क्विन् प्रत्ययस्य कुः इदं तु तत्रैव पादे द्विषष्टितमं सूत्रं भवति। ततः पूर्वं प्रति परशास्त्रस्य सिद्धत्वं भवति। अतः वस्तुतः कुत्वं यद्यपि क्विन् प्रत्ययस्य कुः इत्यनेनापि विधातुं शक्यते, परन्तु तस्य अन्यत्र निमित्तानि, अन्यत्र अवकाशः च वर्तते। अतः प्रकृते क्विन् प्रत्ययस्य कुः इत्यनेन यत् कुत्वं विधीयते तस्य अत्र असिद्धत्वात् निवृत्तिः भवति। चोः कुः इत्यस्य एव च तत्र प्रवृत्तिः भवति इति भावः। सम्यक्। अतः तत्र इदं रूपं सिद्धं भवति। तत्र
कुत्वात् किं लभ्यते? प्राक् भ्याम् इति लभ्यते। तदनन्तरं जष्टुमपि खलु कर्तव्यं। प्राग्भ्याम् इति रूपं सिद्धं भवति। तद्विषये एतेन नोक्तं, परन्तु अस्माभिः अवगन्तव्यं। सम्यक्। नलोपादयः च यथा यथं पूर्ववद् अवगन्तव्याः। एवं खलु। प्राग्भ्यां भ्यामि परतः अचः इत्यस्य प्रवृत्तिः स्याद् वा? लुप्तनकारस्य अञ्चतेः भस्य नैव नास्ति, यतोहि भसंज्ञा सत्यं भ नैव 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 भसंज्ञा नास्ति। भसंज्ञा तु अजादि प्रत्ययपरतः एव भवति। अतः अचः इत्यस्य प्रवृत्तिः नास्ति। अचः इत्यस्य प्रवृत्तिः नास्ति यदि, तर्हि चौ इत्यस्यापि प्रवृत्तिः न भवति। तर्हि अनिदितां हलुपदाय इत्यस्य तु भवत्येव, वा न वा? प्राच् इति शब्दः तु मूलतः भ्यामि परतः अपि लभ्यते एव इति भावः भवतु। तर्हि प्राग्भ्याम् इति लब्धम्। अधुना कथयति अग्रे व्याख्याता, इङ्गितं करोति मूलं प्रति। इत्यादि इति मूले उक्तं खलु, इत्यादि। एवमेव अन्यानि अपि रूपाणि अत्र साधनीयानि इति भावः। कानि तानि कथयति व्याख्याता? प्राग्भिः, यथा प्राग्भ्याम् इति प्रत्ययभेदः वर्तते, अन्या समग्रा अपि प्रक्रिया प्राग्भ्याम् इतिवत्। चतुर्थी विभक्तेः एकवचनस्य रूपं कथयति प्राचे, द्विवचने प्राग्भ्यां, बहुवचने प्राग्भ्यः, पञ्चम्याः एकवचनस्य रूपं कथयति प्राचः, द्विवचने प्राग्भ्यां, बहुवचने प्राग्भ्यः। ततः षष्ठ्यामपि प्राचः इत्येव एकवचने, द्विवचने ओसि परतः कथयति प्राचोः। ततः तदेव नाम ओसि परतः प्राचोः इति साधितं खलु। बहुवचने प्राचां, बहुत्र अस्माभिः प्राचाम् इति प्रयोगः श्रुतः अस्ति। एङ् प्राचां देशे सूत्रकारः स्वयं कथयति। किञ्च तत्र अनन्त्यस्याप्यैकैकस्य प्राचाम्। आरम्भात् कथं तत् सूत्रं? प्लुतप्रकरणे पठितं खलु, तत्रापि प्राचाम् इति आयाति। नाम बहुषु स्थलेषु तत् प्राचाम् इति प्रयोगः कृतः श्रूयते। षष्ठ्यन्तं तत्र एवमत्र साधनीयं। तत् प्राचशब्दात् आम् प्रत्ययः प्राचां, यतोहि चकारान्तशब्दः तत्र। एवं खलु। षष्ठीविभक्तेः एकवचने प्राची, अजादिविभक्तिः परतः वर्तते, अतः। द्विवचने पूर्वदेव प्राचोः, बहुवचने तु प्राक्षु। कथं? प्राच् सु कुत्वं, प्राक् सु, एवं खलु। ततः ककारात् परतः सु इत्यस्य सकारः वर्तते, तस्य आदेशप्रत्यययोः इत्यनेन सूत्रेण षत्वं। प्राक् षु, कषयोः संयोगे क्ष इति संयुक्तः वर्णः सिद्ध्यति, नाम क्ष इति रूपेण श्रवणं भवति, अतः प्राक्षु इति रूपं सिद्धं भवति। समीचीनम्। इति प्रथमः चकारान्तः शब्दः अस्माकं सिद्धः। अग्रिमं चकारान्तं शब्दं कथयति प्रत्यङ् इति। कथं तस्य सिद्धिः भवति इति चेत् तदुच्यते। अपि च अस्य साधनवेलायामेव तत्र अचः अपि च किम् अपरं चौ इति सूत्रद्वयस्यापि स्पष्टीकरणं भविष्यति। तत्प्रयोजनं स्पष्टीभविष्यति, यच्च पूर्वम् आनुषङ्गिकतया किञ्चित् स्मारितं व्याख्यातः। नाम एतत् सूत्रद्वयस्य प्रतीचः इत्यत्र नाम उपयोगः अस्ति, अतः न्याय्यत्वात् तत्र उपन्यस्तम् इति।
अस्तु, आदौ सुटि परतः रूपाणि साधयामः। यद्यपि प्राचशब्दवदेव सुटि परतः रूपाणि प्रत्यङ् प्रत्यञ्चौ प्रत्यञ्चः प्रत्यञ्चं प्रत्यञ्चौ, परन्तु का प्रकृतिः कश्च प्रत्ययः तत्सर्वं विचारणीयं खलु। कथयति व्याख्याता प्रतिपूर्वात् अञ्चेः क्तिन्, एवं खलु। नाम अत्र प्रति उपसर्गः स्वीक्रियते अथवा प्रादिः स्वीक्रियते। तत्पूर्वत्वे अञ्च धातुः, तस्मात् क्तिन् क्विन् पूर्वदेव, एवं खलु। कथयति यण नाम प्रति अञ्च यणसन्धिः भवति, प्रत्यञ्च इति चकारान्तशब्दः लब्धः। कथयति अनिदिताम् इति न लोपः, अनिदितां हलोपधायाः क्ङिति इत्यनेन नकारस्य लोपः भवति, यतोहि सर्वाणि निमित्तानि सन्ति, क्विन् इति ङित् अपि अस्ति परतः, एवं खलु। प्रत्यच् इति शब्दः लब्धः आहत्य सर्वान्ते, सम्यक्। अग्रे कथयति सुबुत्पत्तिः, प्रत्यच् सु, ततः कथयति उगिदचाम् इति नुम्, एवं खलु। प्रत्यनच्, एवं किल। कथयति हल्ङ्यादिना सुलोपः, तत्र प्रत्यच् न उदिचामित्यनेन नुम् कृतः वर्तते खलु। का स्थितिः लब्धा, प्रत्यनच् सु हल्ङ्यादिना सोर्लोपः, चकारस्य संयोगान्तलोपः, सर्वापि प्रक्रिया पूर्वदेव, एवं खलु। प्रत्यन, तदनन्तरं नुमो नकारस्य कुन् प्रत्ययस्य कुः इति कुत्वेन ङकारः इति भावः। प्रत्यङ् इति च तत्र रूपं सिद्धं भवति, सम्यक्। इति प्रथम विभक्तेः एकवचनस्य रूपं सिद्धम्। अग्रे कथयति, किं कथयति पश्यामः। प्रत्यञ्चाविति नाम द्विवचने प्रत्यच शब्दः पूर्वदेवस्य इत्स्यति। औ कथयति प्रत्यच औ इति स्थिते उगिदचाम् इति नुमि, एवं खलु, नुम् भवति। कथयति तन्नकारस्य अनुस्वारे तस्य परसवर्णः ञकारः इति भावः। प्रत्यञ्चौ नाम प्राञ्चौ इति वदेव अत्रापि प्रक्रिया वर्तते, प्रत्यञ्चौ इति सिद्धं भवति। कथयति एवं प्रत्यञ्चः नाम जसि परतः, प्रत्यञ्चम् अर्थात् अमि परतः, प्रत्यञ्चौ अर्थात् औटि परतः, इमानि रूपाणि सिद्धानि भवन्ति, सम्यक्। इदानीम् अत्र शसि परतः प्रतीचः इति यद् रूपं भवति तस्य कथनात् पूर्वं काचित् सैद्धान्तिकी चर्चा क्रियमाणा अस्ति। पश्यामः किमग्रे चर्च्यमानं वर्तते। कथयति ननु प्रति अञ्च् इति स्थिते अन्तरङ्गत्वात् यणीकृते अनिदिताम् इति न लोपे प्रत्यच् इत्यस्मात् शसि नाम शसि परतः असर्वनामस्थानत्वात्, एवं खलु। शस् तु सर्वनामस्थानसंज्ञकः नास्ति। उगिदचाम् इति नुमभावे नाम उगिदचां सर्वनामस्थाने धातुः इत्यनेन नुम् न भवति, सम्यक्। अचः इति अकारलोपे, एवं खलु। एतावता का स्थितिः लब्धा वर्तते, प्रत्यच् शस् अचः इति अकारलोपे, अकारलोपः कृतः, का स्थितिः जाता,
प्रात् य अस् कथयति चौ इति दीर्घो न भवति। एवं खलु प्रात् य प्रात् य च अस् इति स्थितिः लभ्यते। यतोहि तत्र अचः इत्यनेन धातोः अकारस्य लोपः खलु कृतः, अच् इत्यस्य लोपः अकारस्य लोपः खलु कृतः, यणः अनन्तरम् इदमुच्यमानं वर्तते। अतः प्रात् य च अस् कथयति चौ इति दीर्घो न भवति, नाम चौ इत्यनेन दीर्घः तत्र न भवति। कुतः? पूर्वस्य अणः अभावात्। पूर्वः यः अण् अस्ति प्रति इत्यत्र इ, तेन तु यण् प्राप्तः वर्तते प्रत्य इति रूपेण, इकारस्य यण् जातः वर्तते। अतः प्रकृते नाम अत्र च एतस्मात् पूर्वम् अण् एव नास्ति, तर्हि दीर्घः कस्य कर्तव्यः? तदेव कथयति ततश्च प्रत् यच्चः इति स्यात् इत्यतः आह। नाम इदं नाम चौ इत्यस्य प्रवृत्तेः पूर्वमेव प्रत् यच्चः इति अत्र अनिष्टं रूपं स्यात्। यद्यपि शसि परतः प्रयोगः कः अपेक्षितः? प्रतीचः इत्येव प्रयोगः अपेक्षितः। सम्यक्। इत्यतः आह नाम अतः कथयति। किं कथयति? अच इति लोपस्य इत्यादि इति। तत्र कथयति, मूले पश्यन्तु। तत्र किं समाधानम् उक्तवान्? अचः इति लोपस्य विषये अन्तरङ्गोऽपि यण् न प्रवर्तते इति। अकृतव्यूहाः इति परिभाषया, अकृतव्यूहाः पाणिनीयः इति दीक्षितस्य कश्चन सिद्धान्तः वर्तते। प्रकारान्तरेण कथयामः चेत् दीक्षितस्य वचनं भवति यस्य नागेशादिभिः खण्डनं कृतं वर्तते, परन्तु दीक्षितस्य कृतिं वयं पठन्तः स्मः, अतः तदवचनानुसारं तु अस्माभिः तत्र प्रवर्तनीयमेव। सम्यक्। अतः नाम मूले किमुक्तं? नाम अचः इति लोपस्य विषये अन्तरङ्गोऽपि यण् न प्रवर्तते। नाम प्रति अच् इत्यवस्थायां, प्रति अञ्च् इत्यवस्थायां यण् न भवति। प्रकृते तर्हि प्रति अञ्च् इति यण् राहित्यमेव अत्र वस्तुतः स्वीकर्तव्यम् इति भावः। तदेव अग्रे इदमेव व्याख्याता कथयति। अचः इति लोपेन यणनिमित्तस्य अकारस्य विनाशोन्मुखत्वात्, एवं खलु? अचः इति लोपेन, अचः इत्यनेन यः लोपः क्रियते तेन यणनिमित्तस्य अकारस्य, यणनिमित्तः यः अकारः वर्तते तस्य अकारस्य विनाशोन्मुखत्वात् इह यण् न भवति। नाम तस्य तु विनाशः, तस्य तु लोपः कर्तव्यः वर्तते इति कृत्वा प्रकृते यण् न भवति। निमित्तं विनाशोन्मुखं दृष्ट्वा तत्कार्यं न कुर्वन्ति इति तत्र उक्तं खलु। अकृतव्यूहाः पाणिनीयाः इति परिभाषाकथनवेलायां मूले एव उक्तं खलु। तर्हि प्रकृते अचः इत्यनेन लोपः कर्तव्यः अथवा क्रियते कस्य? अच् इत्यस्य। तेन लोपेन यणनिमित्तक अकारस्य, नाम यणः प्रति अञ्च इत्यवस्थायां यण् निमित्तीभूत यणः नाम यणः प्रवृत्त्यर्थं यः अकारः वर्तते तस्य विनाशोन्मुखत्वात्, नाम तस्य लोपः अत्र भवति, अतः कृत्वा यण् न भवति, अत्र यण् न क्रियते इति भावः। सम्यक् इति।
न अन्तरङ्गोऽपि अत्र न प्रवर्तते इति भावः। कथयति ततश्च प्रति अच् अस् इति स्थिते, नाम एवमेव स्थितिः तत्र स्वीकर्तव्या, यण् न कर्तव्यः इति। तत्र अन्तरङ्गत्वात् प्राप्तश्चेदपि निमित्तो अकृतव्यूहाः पाणिनीयः इति परिभाषाबलात् यण् न कर्तव्यः इति भावः। कथयति प्रति अच् अस् इति स्थिते अचः इत्यकारलोपे सति वा न वा, एतेन अकारलोपः भवति। का स्थितिः जायते? प्रति च अस्, कथयति चौ इति इकारस्य दीर्घे प्रति च अस् प्रतीचस् इति रूपं निर्बाधं, नाम इदं रूपम् अत्र सिद्धं भवति इति। एवं खलु। अग्रे उच्यते एतदर्थमेव अचः इति चौ इति च आरब्धं, नाम प्रतीचः इति द्वितीया बहुवचनस्य प्रयोगः तत्र सिद्धः भवतु इत्येतदर्थमेव एतत् सूत्रद्वयं प्राचः इति प्रयोगसाधनवेलायां यदस्माभिः पठितं तद् अत्र आरब्धं वर्तते इति भावः। समीचीनम्। अतः एते सिद्धान्ताः अत्र सन्ति, ज्ञेयाः जागरूकतया। अस्तु, अग्रे कथयति प्राचः पश्य इत्यत्र, नाम कश्चन प्रयोगः। प्राचः पश्य, तत्र प्राचः नाम द्वितीया बहुवचनान्तता वर्तते खलु। कथयति इत्यत्र अल्लोपदीर्घयोः अभावे अपि, नाम प्राचः पश्यति, तत्र प्राचः इति द्वितीया बहुवचनान्तम् इति स्फोरणाय तत्र सकर्मकं धातुम् आनीय तत्सम्बद्धं क्रियापदम् उदाहरणे उपस्थापितवान् पश्य इति रूपेण। अस्तु, तस्यां सकर्मकक्रियायां सत्याम् अतएव प्राचः इति तत्र स्फुटतया स्पष्टीकरणं भवति। आं यत् प्रकृते द्वितीया बहुवचनम् अस्ति, एवं खलु। अन्यथा पञ्चमी षष्ठी वा, तत्रापि एकवचने प्राचः इति रूपं भवत्येव किल। अस्तु, कथयति इत्यत्र अल्लोपदीर्घयोः अभावे अपि, नाम तत्र अल्लोपः यदि न क्रियते, दीर्घः अपि यदि न क्रियते, अनयोः द्वयोः अभावे अपि कथयति सवर्णदीर्घेण एव रूपसिद्धेः, नाम तत्र तु सवर्णदीर्घेणापि रूपसिद्धिः भवितुम् अर्हति, परन्तु प्रतीचः इत्यादौ न भवति। प्रतीचः इत्यादौ विशेषेण इदं विधानद्वयम् आरब्धं प्राचः इत्यादिषु च सत्सु निमित्तेषु इदं विधानद्वयमेव कथ्यते, सवर्णदीर्घः न क्रियते इति भावः न्याय्यत्वात्। सूत्रक्रम मर्यादां पुरस्कृत्य इदं द्वयमेव तत्र वक्तुम् उचितम् इत्यपि अत्र अवगन्तव्यम्। समीचीनम्। अग्रे कथयति भाष्ये तु चौ इत्यारम्भसामर्थ्यादेव अत्र यणनेति समाहितम् इति। एवं खलु। तत्र तु चौ इति आरम्भसामर्थ्यादेव यण् न भवति इति भाष्ये समाहितम् इति भाष्ये उक्तं वर्तते। भाष्ये अकृतव्यूहाः पाणिनीयाः इत्यादिकं किमपि नास्ति इति भावः। यतोहि सेदिवस् शब्दनिरूपणावसरे अग्रे एषा परिभाषा खण्डयिष्यते। निर्मूला, अस्याः मूलमेव किमपि नास्ति, दीक्षितस्य कल्पना एषा। एतद् आदाय दीक्षिताः दीक्षितानुयायिनः दीक्षितो वा यथा यज्ञानि कार्याणि साधयति तानि प्रकारान्तरेणापि सिद्ध्यन्ति इति नागेशः दृढं प्रतिपादयति। तस्य च किञ्चित् गन्धः परिभाषाप्रकरणे एव घ्रापितः व्याख्यात्रा अस्माकं कृते, किञ्चिदत्र किञ्चिदग्रे एवं खलु। अस्तु, अग्रे कथयति
न च प्राचः पश्य इत्यादौ सावकाशत्वम् इति वाच्यम्। एवं खलु। नाम चौ इत्यस्य आरम्भसामर्थ्यात् अत्र यण न भवति इति न वक्तुं शक्यते। कुतः? यतोहि चौ इत्यस्य प्राचः इत्यादिषु सावकाशत्वमस्ति। निर्वकाशत्वं यदि स्यात् चौ इत्यस्य, तदा भवान् वक्तुं शक्नोति स्म यद् आम् अत्र यण न भवति इति। परन्तु अस्य तु अन्यत्र सावकाशत्वमस्ति इति चेत् तथा नास्ति। अन्यत्र क्व सावकाशत्वमस्ति इति सूचयतु इति चेत् कथयति प्राचः पश्य इत्यादिषु। नाम प्राचः इत्यत्र तथा कथम्? एतावत् पर्यन्तं तत्र प्रवचनं कृतं तन्नावगतं वा? कुतः? यतोहि तदेव कथयति सवर्णदीर्घेण एव निर्वाहात्। नाम तत्र तु भोः सवर्णदीर्घेणापि निर्वाहः भवितुमर्हति। अतः तत्र अस्य अवकाशः अस्ति इति न चिन्तनीयम्। अत्रैव अवकाशः वर्तते। अतः चौ इति निरवकाशत्वं भजेत यदि यण स्यात् पूर्वम्। अतः चौ इति आरम्भसामर्थ्यादेव यण अत्र निवृत्तो भवति इति कथयति। इत्यन्यत्र विस्तरः, नाम इति अन्यत्र विस्तरेण इतोपि प्रतिपादितं वर्तते। तत्र अन्यत्र नाम उद्ग्रन्थेषु क्वचित् स्यात् भवतु। अत्र कोष्ठकयोः कश्चन पाठः दृश्यते। किं? वारणादाङ्गं बलीयः इति परिभाषया अचः इत्यल्लोपे सति सवर्णदीर्घ असिद्धेः। तत्र कारणान्तरमपि केनचित् प्रदत्तं वर्तते। परन्तु अस्तु, आदौ इदं कारणमेव अवगच्छामः। एतत् कारणं च अवगत्य ततः परम् अयं पाठः प्रक्षिप्तो वा कथमत्र आगतः एतस्मिन् विषये सम्पादकस्य पादटिप्पणीमपि द्रक्ष्यामः। अस्तु, कथयति वारणादाङ्गं बलीयः। वर्णकार्यापेक्षया अङ्गकार्यं बलीयस्त्वं भजते इति। तत्र अकः सवर्णे दीर्घः इति तु सामान्यतया वर्णकार्यं भवति। पूर्वं कश्चन वर्णः अपेक्षितः, परतः कश्चन वर्णः अपेक्षितः, सवर्णदीर्घः क्रियते। वर्णनिमित्तीकृत्य कार्यं जायमानं यद् भवति तत् वारणं कार्यम् इत्युच्यते। अङ्गमधिकृत्य कृतं कार्यम् अथवा अङ्गाधिकारस्थेन केनचन सूत्रेण कृतं कार्यम् अङ्गम् इति उच्यते। सम्यक्। चौ इति अङ्गाधिकारे अन्तर्भवति। अतः वारणं कार्यं किम्? अकः सवर्णे दीर्घः। आङ्गं कार्यं किं? चौ इति। अतः कथयति वारणादाङ्गं बलीयः इति परिभाषया अचः इत्यल्लोपे सति सवर्णदीर्घ अप्रसक्तेः, नाम अचः इत्यपि आङ्गमेव कार्यद्वयमपि अचः वा चौ वा इति आङ्गमेव कार्यं। तर्हि अत्र अचः इति आदाय अत्र चर्चा क्रियमाणा वर्तते। एवं खलु कथयति अचः इत्यल्लोपे सति सवर्णदीर्घः सिद्धेः। नाम सवर्णदीर्घः तु अत्र न भवत्येव। अचः इत्येव आङ्गं यत् कार्यं वर्तते तस्यैव बलीयस्त्वं भवति, तदेव अत्र प्रवर्तते इति भावः। एवं खलु इति समाधानान्तरमपि अत्र वर्तते। परन्तु कोष्ठकयोः यः पाठः वर्तते ब्रेकेट्स् मध्ये, तं सिद्धान्तं यदि स्वीकुर्मः तर्हि व्याख्यात्रा यदुक्तं सवर्णदीर्घेणैव निर्वाहात् तत्र विरोधो भवति। वा न वा? यद्यपि उभयथापि सङ्गतिः शक्यते, सङ्गतेः कृते क्लेशो नास्ति। एवं किल? अत एव अत्र मोतिलाल बनारसीदास इत्यत्र पादटिप्पणीकारः कथयति, नाम सम्पादकः कथयति, बन्धिनीधृतः पाठः नास्य ग्रन्थस्य, नाम बालमनोरमाग्रन्थस्य पाठः नास्ति। किन्तु केनचित् टिप्पणीरूपेण धृतष्टीकायां लेखकप्रमादात् प्रविष्ट इति भाति। नाम सर्वत्र अयं पाठः न दृश्यते। टिप्पणीरूपेण अयं क्वचित् उच्यते, नाम पादटिप्पणीरूपेण उच्यते, क्वचित् केनचित् लेखकेन मूले अपि अस्य प्रवेशः कारितः वर्तते। अतः अयं पाठः अत्र इतः त्यक्तुमपि शक्यते, परन्तु अस्माभिः तु तथापि अत्र समन्वयनं कृतमेव भवतु। नाम
पाठसमालोचनस्य अयं विषयः। तर्हि एतावता किमायातं किमायातं नाम सर्वाणि रूपाणि सिद्धानि सिद्धप्रायाणि तावदेव, किमपि अन्यदत्र अवशिष्टमिति नास्ति। एवं किल। तत्र मूले प्रतीचः प्रतीचा इत्युक्तम्, अर्थात् तत्र सम्बोधने तु उक्तमेव खलु, हे प्रत्यङ् हे प्रत्यञ्चौ हे प्रत्यञ्चः, द्वितीयापि साधिता इदानीं शसि परतः। प्रत्यञ्चं प्रत्यञ्चौ प्रतीचः तृतीया, प्रतीचा प्रत्यग्भ्यां प्रत्यग्भिः, अत्र यण् भविष्यति। अत्र अन्यानि कार्याणि न भविष्यन्ति, यतोहि अचः इत्यस्य प्रवृत्त्यर्थं भत्वमपेक्षितं, तच्च अजादिप्रत्ययपरतः एव भविष्यति। अचः इति नास्ति चेत् चौ इत्यपि न प्रवर्तते। अतः तत्र तु नाम हलादिविभक्तिः यत्र परतः वर्तते तत्र तु यण् भवति एव, किञ्च सर्वनामस्थानप्रत्ययपरतः अपि यण् भवत्येव इति भावः। अजादिप्रत्ययपरतः भप्रसङ्गः यत्र वर्तते तत्रैव यणः निषेधः अचः इत्यस्य चौ इत्यस्य च प्रवृत्तिः इति भावः। सम्यक्। आं, तर्हि तृतीया प्रतीचा प्रत्यग्भ्यां प्रत्यग्भिः, चतुर्थी प्रतीचे प्रत्यग्भ्यां प्रत्यग्भ्यः, पञ्चमी प्रतीचः प्रत्यग्भ्यां प्रत्यग्भ्यः, षष्ठी प्रतीचः प्रतीचोः प्रतीचां, सप्तमी प्रतीचि प्रतीचोः प्रत्यक्षु इति प्राक् शब्दवदेव अत्र रूपाणि। प्रायशः क्वचित् यण् विषये सिद्धान्तः यः पठितः सः अस्माभिः अत्र स्मर्तव्यः। समीचीनम्। इति तत्र चकारान्तेषु द्वितीयः शब्दः अस्माभिः अत्र पठितः। अधुना तावत् अग्रे अत्र अस्माभिः अग्रिमं शब्दमादाय विशेषः पठनीयः वर्तते। वस्तुतः अग्रे यः शब्दः अस्ति सः अपि चकारान्तः एव। सः वस्तुतः शब्दः भवति अदद्र्यच्, परन्तु सः शब्दः कथं सिद्ध्यति तत्र मूलतः चर्चा अपेक्षिता। कः शब्दः? अदद्र्यच्। तर्हि तत्र मूलतः अस्मान् अग्रे नयन्नस्ति ग्रन्थकारः। अदसशब्दस्यापि काचित् व्यवस्था अग्रे पठ्यमानेन विवेचनेन ज्ञाता भविष्यति। यद्यपि सः शब्दः सकारान्तशब्दानां क्रमे अग्रे पठिष्यते, तथापि अधुना एव चकारान्त अदद्र्यच् इति शब्दव्याजेन अदसशब्दस्यापि विशिष्टा अतिविशिष्टा काचित् व्यवस्था अत्र स्फुटा भविष्यति। या च व्यवस्था पूर्वम् अस्माभिः तत्र प्रकरणानुरोधेन श्रुता वर्तते। सम्यक् भवतु। कथयति व्याख्याता इङ्गितं करोति। अदस् अञ्च इति स्थिते इति मूलं पश्यामः। मूले पङ्क्तिः कुतः आरब्धा इति चेत् अमुम् अञ्चति इति विग्रहे अत्र पूजार्थः स्वीकर्तुं शक्यते। अमुम् अञ्चति, अमुं पूजयति इति भावः, अस्य पूजां करोति इति भावः। अदशब्दः इदं शब्दार्थे प्रयुज्यते खलु, अथवा एतत् शब्दार्थे प्रयुज्यते खलु। सम्यक्। तत्र असौ अमु अमि इत्यादीनि रूपाणि भवन्ति, तानि अनुपदमेव अग्रे साधयिष्यन्ते। अदसोमात् इत्यत्र च श्रुतानि प्रगृह्य प्रकरणे प्रकृतिभावप्रकरणे वा। अस्तु। तर्हि किम् अमुम् अञ्चति इति विग्रहः भवति। इति विग्रहे अदस अञ्च इति स्थिते कथयति क्विनि क्विन् प्रत्यये परतः उपपदसमासे क्विन् इति कृतप्रत्ययः
ऋत्विकदीर्घसर्गदिगूषणिगञ्च युजिकृञ्चाञ्च तत्र ऋत्विकदीर्घसर्गदिगूषणिगञ्च अञ्च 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 इति तत्र सोपपदत्वं गृह्यते इति तत्रैव अस्माभिः व्याख्यातम्। अतः विभिन्नानि उपपदानि अत्र भवितुम् अर्हन्ति। विभिन्नेषु उपपदेषु सत्सु अञ्च धातोः तत्र निपातनसामर्थ्यात् क्विन् प्रत्ययः वक्तुं शक्यः। एवं खलु भवतु। कथयति क्विनि उपपदसमासे उपपदमतिङ् इति अग्रे पठिष्यते। कथयति सुब्लुकि च सति सुब्लुकु भवति। कथयति अदस् अञ्च इति स्थिते एवं किल सुप्रत्ययः अत्र आनीयते तस्य सुब्लुकु भवति अदस् अञ्च नैव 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 न इदं सुब्लुक् समासगतः यः सुप् तस्य लुकः विषये उच्यते। यतोहि अमुम् अञ्चति इति लौकिकविग्रहः। अलौकिकविग्रहः कथम् अदस् अम् अञ्च् सु अत्र उपपदमतिङ् इत्यनेन समासः तदनन्तरं प्रातिपदिकसंज्ञा सुब्लुक् अर्थात् सुबौ धातु प्रातिपदिकः इत्यनेन सुब्लुक् इति भावः व्याख्यातुः। सम्यक् कथयति अदस् अञ्च इति स्थिते क्विन् अस्ति सोऽपि सर्वलोपं प्राप्नोति इति भवन्तः जानन्ति एव। यथा पूर्वं तद्वद् अत्रापि नाम यथा पूर्वं क्विनः सर्वलोपः कृतः तद्वद् अत्रापि इति भावः। कथयति अनिदिताम् इति नलोपे कृते नलोपे कृते अदस् अच् इति स्थिते एवं खलु इति स्थिते सतीत्यर्थः। इत्यस्याम् अवस्थायां तत्र अग्रिमं कार्यमत्र वक्तव्यमस्ति। तर्हि अदस् अच् इति स्थितौ स्मः तत्र अग्रे किं कर्तव्यमस्ति तद् अग्रिमं सूत्रं पठित्वा ज्ञास्यते। अतः अग्रिमं सूत्रम् अधुना पठामः। तच्च सूत्रं भवति एवं विश्वग्देवयोश्चटेरद्गञ्जतावप्रत्यये इति षष्ठं सूत्रम् आङ्गं च सूत्रम् अर्थात् षष्ठाध्याये अङ्गाधिकारे इदं सूत्रं भवति। तत्र पदच्छेदः द्रष्टव्यः। व्याख्याता कथयन्नस्ति आदौ एव अद्रि इति लुप्तप्रथमाकं नाम सूत्रे अद्रि इत्यपि पदमस्ति क्वचित् तद् प्रथमान्तमेव वर्तते परन्तु प्रथमा तत्र नैव न श्रूयते इति भावः लुप्तप्रथमाकं तत् पदं। तर्हि अस्तु क्व अत्र अद्रि इति अस्ति इति पदच्छेदानन्तरं खलु स्पष्टः भविष्यति विषयः। अतः पदच्छेदः आदौ कर्तव्यः अस्माभिः। सूत्रे प्रथमं पदं भवति विश्वग्देवयोः इति षष्ठ्यन्तमिदं पदं भवति। षष्ठीविभक्तेः द्विवचनान्तम् इदं पदं भवति। विग्रहम् अपि अस्य वयं विचारयिष्यामः। ततः तत्र टेः नैव द्वितीयं पदं भवति च इति अव्ययपदं भवति। टेः इति तृतीयं पदं भवति। षष्ठ्यन्तं पदं भवति। षष्ठीविभक्तेः एकवचनान्तं भवति। चतुर्थं पदमस्ति अत्र किम् अद्रि एतद् लुप्तप्रथमाकं वर्तते। व्याख्यात्रा उक्तं खलु नाम अत्र प्रथमा अस्ति परन्तु तस्याः लोपः जातः वर्तते। सम्यक्। ततः कथयति अञ्चतौ एवं खलु अञ्चतौ इति सप्तम्यन्तं वर्तते नाम अञ्चति इति स्थिपानिर्देशः कृतः स्यात् तत्र सप्तमीविभक्तेः एकवचनान्तं भवति अञ्चतौ। पञ्चपदानि जातानि। अप्रत्यये षष्ठं पदम् इति सप्तम्यन्तं वर्तते। सम्यक्। तत्र अप्रत्ययः इत्यस्य विशेषेण विग्रहः अग्रे वक्ष्यते। सामान्येन वयम् अपि पश्यामः। आदौ विश्वग्देवयोश्च इत्यस्य विग्रहः द्रष्टव्यः। तत्र विश्वक् च देवश्च
एवं खलु विश्वग्देवौ तयोः विश्वग्देवयोः सम्यक्। ततः अविद्यमानः प्रत्ययः अप्रत्ययः तस्मिन् अप्रत्यये इति सद्यः भवतु। कश्चन विशेषः अत्र यदि अस्ति तर्हि व्याख्याता कथयिष्यति। समीचीनम्। प्रकृते नाम अयम् उत्तरपदे इत्यस्मिन् अधिकारे सूत्रं पठ्यते। अलुगुत्तरपदे तस्य अनुवर्तनमत्र भवति। अपि च आसर्वनाम्नः इति सर्वनाम्नः इत्यस्य अपकर्षणम् अत्र भवति, अनुकर्षणम् अत्र भवति। तद् अग्रे द्रक्ष्यामः। भवतु इदानीं व्याख्यातारम् अनुसरामः। किं कथयति इति चेत् सूत्रार्थं प्रति गच्छति। अनयोः इति मूले पश्यन्तु। अनयोः नाम कयोः? विश्वग्देवशब्दयोः इति। एवं खलु। सर्वनाम्नश्च कथयति। सर्वनाम्नः इति कथयति चकारेण आसर्वनाम्नः इत्यतस्तदनुकर्षणादिति भावः इति। एवं खलु। तत्र आसर्वनाम्नः 91तमं सूत्रं भवति। नाम इतः प्राक्तनमेव सूत्रं भवति। अतः तस्यापि अत्र स्वीकारो भवति इति भावः। एवं खलु। अतः ततः तस्य अनुवर्तनं वा अनुकर्षणं वा स्वीक्रियते अथवा क्रियते इति भावः। कुतः अनुकर्षण इति शब्दम् उक्तवान्? अनुवर्तनम् इत्येव खलु वक्तुं शक्यते। षष्ठाध्यायः तृतीयः पादः तत्रापि 90तमं सूत्रं खलु, 92तमं सूत्रं खलु इदं। किम्? एवं सत्यं। विश्वग्देवयोश्च टेरद्र्यञ्चता बलो। तत्र इतः प्राक्तनमेव सूत्रं वर्तते आसर्वनाम्नः इति। नाम अनुकर्षणम् अपि वक्तुं शक्यते। अनुकर्षणम् अनुवर्तनम् इति समानः एव विषयः। अपकर्षणम् इत्यस्यापि सः विषयः भवितुमर्हति, परन्तु सामान्येन अपकर्षणम् इति व्यवहारः व्याकरणशास्त्रे अनुवृत्त्यादिसन्दर्भे अग्रे विद्यमानं यत् सूत्रं ततः कस्यचित् अपकर्षणम् अथवा कस्यचित् पदस्य स्वीकारः अपकर्षणशब्देन उच्यते इति भावः। अस्तु। ततः किं कथयति अग्रे चेत् अप्रत्ययान्त इति तद्विषये कथयति। किं? सूत्रे अप्रत्ययः इत्यत्र नित्यम् अश्रूयमाणत्वात् अविद्यमानः प्रत्ययः क्विवादिः यस्मात् इति बहुव्रीह्याश्रयणात् इति भावः। एवं खलु। सूत्रे अप्रत्ययः इति शब्दः खलु पठितः। अप्रत्यये तत्र अप्रत्यय इति शब्दः वर्तते। तत्र कथनं इत्यत्र नित्यम् अश्रूयमाणत्वात् अविद्यमानः प्रत्ययः। नाम तस्य नित्यतया तत्र श्रवणं न स्यात् कस्य प्रत्ययविशेषस्य। अतः अविद्यमानः प्रत्ययः सः कः? क्विवादिः। नाम सर्वलोपः तस्य स्यात् इति भावः। सर्वलोपी प्रत्ययः एव तत्र अपेक्षितः इति बहुव्रीह्याश्रयणात् इति भावः। नाम मूले यदुक्तं किम्? अनयोः सर्वनाम्नः टेः अद्र्यादेशः। नाम विश्वकशब्दः यः वर्तते तस्य टीभागः यः वर्तते, तत्र देव इति यः शब्दः वर्तते तस्य च यः टीभागः वर्तते, पुनः सर्वनामशब्दः यः वर्तते तस्य च यः टीभागः वर्तते, तस्य टेः अद्र्यादेशः इत्युक्तम्। अद्र्या नाम अद्रि इति आदेशः स्यात् इति एकः अर्थः खलु। ततश्च प्रत्ययान्ते नाम अप्रत्ययान्ते अञ्चतौ परे। नाम अविद्यमानः प्रत्ययः क्विवादिः, नाम तत्र एतादृशः प्रत्ययः न स्यात् इति तत्र बहुरीः आश्रितः वर्तते इति सूत्रार्थः। इतः अग्रे अत्र
कः विशेषः वर्तते, कः अत्र मूलशब्दः लब्धः भविष्यति इत्येतत् सर्वं वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः 59 पाठः अथवा 59तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।